श्रीमन्नारायणीयं 15வது दशकं स्थितित्स कमलोद्भवरागम् मदिरिह गुणसक्ता बन्धगृद्देष्वसक्ता द्वममृतकृतुबरुन्दे भक्तियोगस्तु शक्तिं महदनुकमलभ्या भक्तिरेवात्र साध्या कपिलधनुरिति त्वं देवहूद्यैनगादिः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान् अभिहृदभिदसाक्षी भूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलधनुरिति त्वं देवहूद्यैनगादिः प्रकृतिगतगुणौकैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन्मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलधनुरिति त्वं देवहूद्यैनगादिः विमलमधिरुपात्रैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलयेतानुवेलं कपिलधनुरिति त्वं देवहूद्यैनगादिः मम गुणगणलीलाकर्णनै कीर्तनात्यैर्मयि सुरसरिदोगप्रज्ञचित्तानुवृद्धिः भवति परमभक्तिः साहि मृत्योर्विजेत्रीं कपिलधनुरिति त्वं देवहूद्यैनगादिः अहह बहुलहिंसा सञ्चितार्थैर्कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशदिः गृहसक्तो यादनामय्यभक्तः कपिलधनुरिति त्वं देवहूद्यैनगादिः युवति जडरकिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधपीडयोल्लङ्घ्य बाल्यम् पुनरभिपदमुह्येत्येव दारुण्यकाले कपिलधनुरिति त्वं देवहूद्यैनगादिः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणात्वोपगामी महि निहितमकामं कर्मदोदत्पदार्थं कपिलधनुरिति त्वं देवहूद्यैनगादिः इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्कैः विमलमधिरतासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां परम किमु बहूत्या त्वद्पदाम्बोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विदूयामयान्मे गुरुपवनपुरेश त्वय्युपादत्स्वभक्ति श्रीहरे नमः।